आचार्य द्वितीय खंडे साहित्य विभागे तृतीय प्रश्नपत्रम काव्य प्रकाशाष्टमोल्लासे गुणांतर्भाव विवेचनम परस्परम अंतर्भाव है गुणानाम इति। डॉक्टर सीताराम शर्मा प्राचार्य विभागाध्यक्षस्य राजकीय धुलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर जयपुरम। आचार्य वामन मतानुसारम काव्य शोभायाः कर्तारो धर्माः गुणाः इति पूर्वमेव उक्तम्। इत्याशयः शब्दार्थ्यो धर्माः खलु ये काव्य शोभां कुर्वन्ति ते च ओज प्रसादादय 10 बन्धस्य पदरचनायाः शब्दस्य वा गुणाः सन्ति तथैव अर्थगुणाः अपि भवन्ति कथितं तेन इति वामनस्य मते। ओजः प्रसाद श्लेष समता समाधि माधुर्य सुकुमार्योदारतार्थ व्यक्ति कांतयो बंधुगुणाः शब्दानां गुणानां यथा नामानि सन्ति तथैवार्थगुणानां नामानि किन्तु तेषां लक्षणानि भिन्नानि भिन्नानि यथा 10 शब्दगुणानां लक्षणानि। प्रथमो गाढबन्धत्वमोजः, द्वितीय शैथिल्यं प्रसादः, तृतीयो मसृणत्वं श्लेषः, चतुर्थो मार्गाभेदः समता, पंचमो आरोहावरोहक्रमः समाधि, षष्ठः पृथक्पदत्वं माधुर्यं, सप्तमो अजरठत्वं सुकुमार्यम्, अष्टमो विकटत्वम उदारता, नवमो अर्थव्यक्तिर्हेतुत्वम अर्थव्यक्ति, दसमो औज्ज्वल्यम कांति। अनेनैव 10 गुणानां लक्षणानि पुनः प्रस्तुतानि। अर्थस्य प्रौढिरोजः अर्थगुणः इति। अर्थस्य प्रौढिरोजः प्रथमो, द्वितीय अर्थवैमल्यं प्रसादः, तृतीयो घटनाश्लेषः, चतुर्थो अवैषम्यं समता, पंचमो अर्थदृष्टि समाधि, षष्ठो उक्तिवैचित्र्यं माधुर्यं, सप्तमो अपारुष्यं सुकुमार्यम्, अष्टमो अग्राम्यत्वम उदारता, नवमो वस्तुस्वभाव स्फुटत्वम अर्थव्यक्ति, दसमो च दीप्तरसत्वम कांति। आचार्य वामनेन ये विभाग शब्दार्थ गुणयो कृतः स विभाग नैव स्वीकृतः मम्मटाचार्येण। मम्मटाचार्य न स्वीकरोति इति। ते गुणान् शब्दार्थयो धर्मा न मन्यमाना रसस्य धर्मः इति स्वीकुर्वन्ति। अनेन कारणेन तेषां मते शब्दगुणस्यार्थगुणस्य वा विभागः नैव कर्तुं समर्था भवन्ति। अस्यातिरिक्तं वामनेन ये 10 प्रकारकाः गुणाः स्वीकृताः तेषां स्थाने केवलं मम्मटाचार्येण 3 एव गुणाः कथिता। अनेनैव कारणेन आचार्य मम्मटेन ओज प्रसाद माधुर्याणां 3 लक्षणानि प्रस्तुतानि। तदनन्तरं शेषवामन गुणानाम् अंतर्भावः तेषामेव कृतः। वामनोक्त शब्दगुणानां खंडनं पूर्वं प्रस्तुतमत्र। केजे अंतर्भवन्त्येषु दोषत्यागात् परेश्रिताः अन्ये भजन्ति दोषत्वं कुत्रचिन् ततो 10। एतेषु 10 गुणेषु केचित् तु ओजः प्रसाद माधुर्य गुणेषु अंतर्भूताः भवन्ति, अपरे च दोषभावरूपाः भवन्ति। केचन कुत्रापि गुणाः न सति दोषाः भवन्ति, अत एव 10 गुणा नैव स्वीकर्तुं समर्थाः भवन्ति आचार्याः इति मम्मटे नोक्तम्। वामनोक्त 10 शब्दगुणेषु श्लेषः, समाधि, उदारता, प्रसादः एते 4 तु ओज गुणांतर्गते समाहिताः, अर्थात ओज गुणे एव अंतर्भूताः भवन्ति। एते 4। मसृणत्वं श्लेषः इति श्लेषलक्षणे मसृणत्वस्याभिप्रायं यस्मिन् सति बहून्यपि पदानि एकवद् भासन्ते। अनेकानि पदानि एकवत् दृश्यन्ते। अनेक पदानाम् एक पद समानं प्रतीति उपश्लेषः आरोहावरोह क्रमेण क्रम रूपेण समाधि
विकटत्वम उदारता ओजो मिश्रित शैथिल्यम प्रसादश्च चत्वारः ओजस्यांतर्गते अंतर्भूताः भवन्ति। पृथक् पदत्व माधुर्यम तु मम्मटेनेन स्वीकृतम्। अवृत्तिर्मध्यवृत्तिर्वा माधुर्ये घटना तथा इति सूत्रे अवृत्ति समासरहिता रचना वा माधुर्य व्यंजकत्वेन प्रतिपादकत्वं प्रकारांतरेण स्वीकृता। अर्थव्यक्ति प्रसाद गुणैव समाहिता। मार्गभेद स्वरूपिणी समता कुत्रचित् दोषः भवति। यथा मातंगा किं वल्गितै इति उदाहरणे सिंहस्य वर्णने तृतीय चरणे कोमल मार्गस्य परित्यागं गुणः तस्य त्यागं न कृत्वा चेत् मार्गभेदः भवेत् तर्हि तु स अत्रैव दोषः स्यात्। अतएव समता गुणरूपेण न स्वीकर्तव्यं। कष्टत्वं ग्राम्यत्वं च दोषो कथिते सति तयोर्परित्यागं क्रमशः अपारुष्य रूपेण सोकुमार्यः औज्ज्वल्य रूपेण कांति गुणोपि दोषाभाव रूपेण स्वीकृतो। अतएव 10 शब्दगुणाः नोचिताः भवन्ति। अनेन प्रकारेण आचार्य मम्मटेन वामनोक्त 10 गुणानाम् अंतर्भावो 3 गुणेषु एव स्वीकृतः। साम्प्रतं वामनोक्तान् 10 अर्थगुणान् खण्डयति आचार्य अर्थगुणानाम् अनुपपत्तिं प्रदर्शयति। पदार्थे वाक्य रचनम वाक्यार्थे च पदाभिधा प्रोढ़िर्व्यास समासौ च साभिप्रायत्वमस्य च। अर्थात पदस्य प्रतिपाद्यार्थे वाक्य रचना वाक्यस्य प्रतिपाद्यार्थे पदरचनानयो कथनं करणेन विस्तारेण संक्षेपेण च अर्थस्य विशेषरूपत्वेन साभिप्रायत्वम इति 5 प्रकार का प्रोडी भवति। अनेन प्रकारेण ये प्रोडी ओज इत्युक्ता स तु वैचित्र्यमात्रेणेव न तु गुणः यतो हि तं विना अपि काव्य व्यवहार भवेत् इति। अपुष्टार्थत्वम् अधिकपदत्वम् अनवीकृतत्वम् अमंगलाश्लीलत्वं ग्राम्यत्वस्य च निराकरणेन साभिप्रायत्वरूपेण ओजः ओजगुणस्य अपरस्वरूपम् अर्थवैमल्यरूपो प्रसादः उक्तिवैचित्र्यरूपो माधुर्यम् अपारुष्यरूपेण सुकुमार्यम् अग्राम्यत्वरूपेण च उदारता गुणः दोषाभावान्तर्गते गुणः स्वीकृतवन्तः आचार्याः। स्वभावोक्त्यालंकारेण रसध्वने च तथा गुणीभूत व्यंग्येन वस्तुनः स्वभावस्य स्पष्टतारूपेण अर्थव्यक्ति दीप्तरसत्वरूपेण कांतिश्च स्वीकृताः। क्रमकौटिल्य अनुल्वणत्व उपपत्ति योग रूपेण रचना स्वरूपो श्लेषो अपि वैचित्र्यमात्रेणैव अस्ति। अवैषम्य रूपेण समतायाः अभावो दोषः भवेदिति समता दोषाभाव मात्रं न तु गुणरूपेण। अर्थात समता अपि गुणो नास्ति तथापि दोषो अवैषम्य रूपेण समताया अभावे दोषः इति। यतो हि क एषः ज्ञानवान् भवेत् य अन्य प्रकरणे अन्यं वदेत् यदि च अयोनि अन्यच्छाया योनि इति अर्थस्य दर्शनं न भवेत् तर्हि तु कथं काव्य निर्माणं भवेत्। अतएव अर्थदृष्टिरूपेण समाधि नैव गुणः। वामनेनोक्तम अर्थदृष्टि समाधि इति प्रकारेण विवेचनं कृतम् इत्याधिकृत्य उक्तं मम्मटेन मम्मटाचार्येण उक्तम् अनेनैव। समाधि गुणस्य इत्थं लक्षणं कृत्वा भेदद्वयं कृत्वं वामनेन। अर्थो द्विविधो अयो नित्यरन्यच्छाया योनिश्च। अर्थदर्शनस्य नाम समाधि समाधि अपर नाम अर्थदर्शनस्य नाम समाधि इत्युक्तम्। अर्थस्य प्रकारद्वयम् अयोनि एकारेण कवे कल्पना मात्रेण उद्भूतो अर्थः अपरो च
अन्यच्छायाम आधृत्य वर्णितो अर्थ है। द्विविधो अर्थ है समाधिर्नाम गुणेति स्वीकृतम। अस्मिन् विषये ग्रंथकारेणोक्तं यत् द्विविधम अर्थम विना तु कवे काव्य रचना नैव संभवा, अतः अयं तु काव्य हेतु गणनायां भवेद इति न तो काव्यस्य गुण रूपेण कथितव्यम। अतएव वामनोक्ता 10 गुणाः अर्थ शब्द गुणौ कथितौ तान् भिन्ना नैव स्वीकर्तव्या इति विवेचनं प्रस्तुतम्।